ओम वाजशमे प्रसवशमे प्रयतिशमे प्रसिद्धिशमे धीतिशमे क्रतुशमे स्वरशमे श्लोकशमे श्रवशमे श्रुतिशमे ज्योतिशमे सुशमे जनेन कलवन्तं महाप्राणशमे पानशमे व्यानशमे सुशमे चितञ्जमादितञ्जमे वाक्षमे मनशमे चक्षुषमे श्रोत्रञ्जमे दशशमे बलञ्जमे जनेन कलवन्तं ओजशमे सहशम आत्माशमे तनुशमे सर्वचमे वर्मचमे अंगानि च मे स्त्रीणि च मे परोगुंखि च मे शरीराणि च आयुष मे जरा च मे जनेन कल्पन्तं ज्येष्ठं च माधिपत्यं च मे मन्युष मे भाम च मे मश मे वश मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरिघिमा च मे ध्रादिमा च मे व्रतं च मे व्रतिश मे जनेन कल्पन्तं सत्यं च मे सदा च मे जग च मे धनं च मे विश्वं च मे मह च मे क्रीडाश्च मे मोदश मे जातं च मे जनिगमानं च मे सूक्तं च मे सुकृतं च मे जनेन कल्पन्तं ऋतं च मे व्रतं च मे यक्ष्मं च मे नामयश मे जीवातुष मे दीर्घायुतं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जनेन कल्पन्तं जन्ता च मे धरदाक्ष मे क्षेम च मे धृतिश मे विश्वं च मे ज्ञात्रं च मे सूच मे प्रसूच मे शीरं च मे लय च मे जनेन कल्पन्तं सञ्च मे मय च मे प्रियं च मे नुकाम च मे काम च मे सौमन च मे भग च मे द्रविणं च मे भद्रं च मे श्रेय च मे वसीय च मे जस च मे जनेन कल्पन्तं ऊक् च मे सुनृता च मे रह च मे घृतं च मे मधु च मे शक्ति च मे सपीति च मे कृष्टि च मे वृष्टि च मे जयद्रं च मे ओद्वितीयं च मे जनेन कल्पन्तं रैष मे रायष मे पुष्टं च मे ऋषि च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णधरं च मे गुह्यवं च मे क्षितं च मे नं च मे सुच मे जनेन कल्पन्तं विदं च मे वेद्यं च मे भूतं च मे भौग्य च मे सुगं च मे सुपत्यं च मर्दं च मरिति च मे क्लब्धं च मे क्लब्धि च मे मति च मे सुमति च मे जनेन कल्पन्तं व्रिया च मे जवा च मे माघा च मे तीरा च मे मुद्गा च मे खल्वा च मे प्रियंगव च मे नम च मे श्यामागा च मे नीवारा च मे गोधूमा च मे मसूरा च मे जनेन कल्पन्तं अस्मा च मे मृदिका च मे गिरे च मे पर्वता च मे सिकता च मे वनस्पते च मे श्यामं च मे लोहं च मे शीचं च मे त्रिपुष मे जनेन कल्पन्तं जनेन कल्पन्तं अग्निशम आपश मे वीरुदशम उपदेश मे कृशप्रजा च मे कृशप्रजा च मे ग्राम्या च मे वसवारण्या च मे वितं च मे विति च मे भूतं च मे भूति च मे जनेन कल्पन्तं वसु च मे वस